अम्मे नारायणा देवी नारायणा लक्ष्मी नारायणा भद्रे नारायणा अम्मे नारायणा देवी नारायणा लक्ष्मी नारायणा भद्रे नारायणा। देवी नारायणीयं दशकं 17 सुदर्शन कोसल प्राप्ति। युधाजितं शत्रुजितं च हत्वा रणाङ्कणस्थानुतिभिः प्रसन्ना सुबाहुमुख्याननुगृह्य भक्तान् सर्वेषु पश्यत्सु तिरोददात। पृष्ठो नृपान् प्राह सुदर्शनस्तान् दृष्टा भवद्भिः खलु सर्वशक्ता या निर्गुणा योगिभिरप्यदृश्या दृश्या च भक्तैः सगुणा विनीतैः या राजसीदं सृजतीव शक्तेर्या सात्विकी पालयतीव विश्वं या तामसी संहरतीव सर्वं सद्वस्तु सैवान्यदसत्समस्तम् भक्तार्तिहन्त्री करुणामयी सा भक्तद्रुहां भीतिकरी प्रकामम् वसन् भरद्वाज तपोवनां ते चिराय मात्रा सहतां भजेऽहम् तामेव भक्त्या भजतेह भुक्तिमुक्तिप्रदामस्तु शुभं सदा वः श्रुत्वेदमानम्रमुखास्तथेति संयन्त्र्य भूपाश्च ततो निवृत्ताः सुदर्शनो मातृवधू समेतः सुबाहुमापृच्छ रथाधिरूढः पुरीमयोध्यां प्रविशन् पुरेव सीतापतिस्तोषयति स्म सर्वान् लीलावतीं प्राप्य विमातरञ्च नत्वा विषण्णां हतपुत्रतातां सदुक्तिभिः कर्मगतिः प्रबोध्य सनान्त्वयामास महेशि भक्तः जनेषु पश्यत्सु सुदर्शनोऽत्र त्वां पूजयित्वा गुरुणाभिषिक्तः राज्ये त्वदीयं गृहमाशु कृत्वा पूजाविधानादि च संव्यधत्त तस्मिन् रूपे त्वत्सदनानि कृत्वा जनाः प्रतिग्राममपूजयंस्त्वां काश्यां सुबाहुश्च तथा करोत्ते सर्वत्र पेतुः करुणाकटाक्षाः न कर्मणा न प्रजया धनेन न योगसाङ्ख्यादिविचिन्तया च न च व्रतेनापि सुखानुभूतेर्भक्त्यैव मर्त्यः सुखमेति मातः नाहं सुबाहुश्च सुदर्शनश्च न मे भरद्वाजमुनिः शरण्यः गुरुः सुहृद्बन्धुरपि त्वमेव महेश्वरि त्वां सततं नमामि। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तु ते। जय आदिपराशक्ति की जय।